ॐ हरि ओम हरि ओम हरि ओम ॐ हरि ओम हरि ओम। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। गुं गुरुभ्यो नमः। हरि ओम। पावतानः सरस्वती बाजे बिर्बाजिने वाति जगयं वष्टुधिया वसु चोदयितरे सूर्यकानाञ्चे तन्ते सुमते नाम जगन्नाथे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वाभिराजते जत जाग्रतः दूरम् उदयितेत्युत ऐते दैवम् तत ॐ इत्यों सुप्तस्य तथा एव एति दूरङ्गममिति दूरम् गमम् ज्योतिवम् ज्योतिः एकम् तत मे मनः शिव संकल्पमिति शिव संकल्पम् अस्तु जेन कर्माणि अपसः मनीषिणः जगने कृण्वन्ति विदथेषु धीराः जत अपूर्वम् दक्षम् अन्तरित्यन्तः प्रजानामिति प्रजानाम् तत मे मनः शिव संकल्पमिति शिव संकल्पम् अस्तु जत प्रज्ञानमिति प्रज्ञानम् उत चेतः धृतिः च जत ज्योतिः अन्तः अमृतम् प्रजामिति प्रजासु तस्मात् न ऋते किम् चन कर्म क्रियते तत मे मनः शिव संकल्पमिति शिव संकल्पम् अस्तु जेन इदम् भूतम् भुवनम् भविष्यत् परिगृहीतमिति परिगृहीतम् अमृतेन सर्वम् जेन जगन्यः तायते सप्त होतेति सप्त होता तत मे मनः शिव संकल्पमिति शिव संकल्पम् अस्तु हरि ओम।